द्वितीयः पादः भूवादयो धातवः उपदेशे जनुनासिकैत् हलन्त्यं न विभक्तौ तुष्माः आदिर्गिटुडवः सप्रत्ययस्य चुटु लषट्वतद्धिते तस्य लोपः यथा सङ्ख्यमनुदेशसमानां स्वरितेनाधिकारः अनुदात्तङ्गितात्मने पदं भावकर्मणोः कर्तरि कर्म व्यतिहारे न गति हिंसार्थेभ्यः इतरेतराण्योऽन्योपपदाच्च निर्भिषः परिव्यवेभ्यज्ञः विपराभ्यां जेः आमोदो नास्य विहरणे क्रीडोऽनुशं परिभ्यश्च समवप्रविभ्यस्थः प्रकाशनस्थेयाख्ययोश्च उदोनूर्ध्वकर्मणि उपानमन्त्रकरणे अकर्मकाच्च उद्भिभ्यां तपः आङो यमहनः समो ग्रह्मिच्छि प्रच्छे स्वरत्यर्थेश्रुविधिभ्यः नेशमुपविभ्यो ह्वः स्पर्धयामाङः गन्धनावक्षेपनसेवनसहसिक्य प्रतियत्नप्रकथनो प्रयोगेषु क्ण्यः अधिप्रशहने वेस्सब्दकर्मणः अकर्मकाच्च सम्मानोत्सञ्जनाचार्यकरणज्ञानभृतिविगरणव्ययेषु नियः कर्तृस्थे च शरीरे कर्मणि वृत्तिसर्गतायनेषु क्रमः उपपराभ्याम् आङ उद्गमने व्यपादविहरणे प्रोपाभ्यां समर्थाभ्याम् अनुपसर्गाद्वा अपन्यविज्ञः अकर्मकाच्च सम्प्रतिभ्यामनाध्याने भासन उपसंविभासाज्ञानयत्नविमत्तुपमन्त्रणेषु वदः व्यक्तवाचां समुच्चारणे अनोरकर्मकात् विभाषाभिप्रलापे अवाद्ग्रहः समप्रतिज्ञाने उदश्चरसकर्मकात् समस्तृतीयाजुक्तात् दानश्च साचित्चतुर्थ्यर्थे उपाद्यमस्वकरणे ज्ञास्वुस्मृदिशां सनः नानोर्जिज्ञः।